की जय। तलोऽम्पयः पृथिव्यां पयो भूगदेवयो दिव्यन्तरिक्षे पयोधाः पयस्वकीर्णदिशः सन्तु मयम्बा। हरिः ओं मां दधिक्रामणो अकारिकं दिशो रसस्य वाजिनः सुरभिनो मुखाकरतृण आयुभोगितारिकता। ॐ महासहस्रासि रेखाः पुरुखाः सहस्राक्षः सहस्रपादः सभूमिगो सर्वतु सुकृतवात्यतिष्ठदशाङ्गुलं पुरुष एवेदग्गो सर्वं यद्भूतं यच्च भाव्यं भूतामृतत्वस्य सानो यदान्नेन तिरोहते। तावानस्य महिमा तो जायश्च पुरुषः पादोष्य विश्वभूतानि त्रिपादस्य मृतं देवी पादोर्ध्व उदय पुरुषः पादोष्येह भवपुनः ततो विकुवन् ततो विराजयत विराजो अधिपुरुषः सजातो अत्यरिष्यत पश्चात् भूमिमथो पुरः। तस्माद्यज्ञात् सर्वहुतारे संप्रेतात् खाली थाली दे तो भाई खाली थाली दे करे वायव्या नारण्या ग्राम्याश्च दे। तस्माद्यज्ञात् सर्वाहुतरिषः सामाधियज्ञेरे छन्दाघोषे जगणेरे तस्माद्यजो तस्माद्जायत तस्मादस्वादायन्त यन्तजे केचो भयादतः तावो हजगणेरे तस्माज्जाता अजावयः। पञ्चगणं हरिहिमरोक्षन् पुरुषञ्जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च ते यद्पुरुषं यदधो परिधाव्य कल्पयन् मुखं किमस्यादे किं बाहो किमुरुपादा उच्यते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ओरोतादस्य हतवैश्यः पद्भ्याङ्कुशूद्रो अजायत। चन्द्रमायनशोराचक्षुः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्यामासीदन्तरिक्षद्घोषेष्णोर्ध्योः समवर्तत। पद्भ्यां भूमिशः लोकान् अकल्पयन्।